विश्रुतात्मा सुरार्यः गुरुर्गुरुतमो धाम सत्यसत्यपराक्रमः निमिषो निमिषश्रग्वी वाचस्पतिरुदारधीः अग्रणीर्धामणिः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपाद आवर्तनो निवृत्तात्मा संवृतः सम्प्रवर्धनः संवर्तको मन्येरनिलो धरणीधरः सुप्रसादप्रसन्नात्मा विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जन्मरुनारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्युतिः सिद्धार्थसिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषा हि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टप्रकाशनः ओजस्तेजो द्युतिधरप्रकाशात्मा प्रतापनः रुद्रस्पष्टाक्षरो मन्त्रश्चन्द्रांशो भास्करद्युतिः अमृतांशो भवो भानो शशबिन्दुस्वरेश्वरः औषधम् जगदस्येतु सत्यधर्मपराक्रमः भूतभव्यभव